ॐ श्रीगणेशसहस्रनाम स्तोत्रम्। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धि प्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनाशनः कुमारगुरुरीशान पुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंह वाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः संमितो मितः कुष्माण्ड सम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्यमयपुरान्तःस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धु सलिलः पूषदन्तभित् उमाङ्ककेली कुतुकी मुक्तिदः कुलपावनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदैत्यश्रीः पादाहतिजितक्षितिः सद्यो जातः स्वर्णमुञ्ज मेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रसहनो गुणीनाद प्रतिष्ठितः सुरूपः सर्वनेत्रादि वासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थितः चित्राङ्गः श्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिर्ध्वजी देवदेवः स्मरः प्राण दीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देव त्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भु कोपहा शम्भुहास्यभूः शम्भुतेजाः शिवाशोक हारी गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा कुकुप्श्रुतिः ब्रह्माण्डकुम्भसिद्धव्योम भालः सत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषोऽग्न्यर्कसोमदृक् गिरीन्द्रैकरदो धर्मा धर्मोष्ठः सामवृंहितः ग्रहर्क्षदशनो वाणी जिह्वो वासवनासिकः भूमध्यसंस्थितकरो ब्रह्मविद्यामदोदकः कुलाचलांसः सोमार्क। घण्टो रुद्रशिरोधरः। नदीनदभुजः सर्पाङ्ग गुलिकस्तारकानखः। व्योमनाभिः श्रीहृदयो मेरुपृष्ठोर्णवोदरः। कुक्षिस्थयक्षगन्धर्व रक्षः किन्नरमानुषः। पृथ्वीकटिः सृष्टिलिङ्गः शैलोरूर्ध्वसृजानुकः। पातालजङ्घो मुनिपात्का लाङ्गुष्ठस्त्रयीतनुः। ज्योतिर्मण्डललाङ्गूलो हृदयालान् निश्चलः। वृतपद्मकर्णिकाशाली वियत्केलिसरोवरः। सद्भक्तध्यानिनिगडः पूजावारिनिवारितः। प्रतापी काश्यपो मन्ता गणको विष्टपी बली। यशस्वी धार्मिको जेता प्रथमः प्रमथेश्वरः। चिन्तामणिर्द्वीपपतिः कल्पद्रुमवनालयः। रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः। तीव्राशिरोधृतपदो ज्वालिनी मौलिलालितः। नन्दानन्दितपीठश्रीर्भोगदो भूषितासनः। सकामदायिनी पीठः स्फुरद्दुग्रासनाश्रयः। तेजोवती शिरोरत्नं सत्यानित्यावतंसितः। सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः। लिपिपद्मासनाधारो वह्निधामत्रयालयः। उन्नतप्रपदो गूढ गुल्फः संवृतपार्ष्णिकः। पीनजङ्घः श्लिष्टजानुः स्थूलोरुः प्रोन्नमत्कटिः। निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः। पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः। भग्नवामरदस्तुङ्ग सव्यदन्तो महाहनुः। अश्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः। स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः। सर्पहारकटिसूत्रः सर्पयज्ञोपवीतवान्। सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः। सर्पकक्षोदराबन्धः सर्पराज्योत्तरच्छदः। रक्तो रक्ताम्बरधरो रक्तमालाविभूषणः। रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः। श्वेतः श्वेताम्बरधरः श्वेतमालाविभूषणः। श्वेतातपत्ररुचिरः श्वेतचामरवीजितः। सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः। सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः। सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम्। सर्वदेववरः शार्ङ्गी बीजपूरी गदाधरः। इक्षुचापधरः शूली चक्रपाणिः सरोजभृत्। पाशीधृतोत्पलः शाली मञ्जरीभृत्स्वदन्तभृत्। कल्पवल्लीधरो विश्वा भयदैककरो वशी। अक्षमालाधरो ज्ञान मुद्रावान् मुद्गरायुधः। पूर्णपात्री कम्बुधरो विधृताङ्कुशमूलकः। करस्थाम्रफलश्च्यूत कलिकाभृतकुठारवान्। पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः। भारती सुन्दरीनाथो विनायकरतिप्रियः। महालक्ष्मीप्रियतमः सिद्धलक्ष्मीमनोरमः। रमा रमेश पूर्वाङ्गो दक्षिणो मामहेश्वरः। महीवराह वामाङ्गो रतिकन्दर्पपश्चिमः। आमोदमोदजननः सम्प्रमोदप्रमोदनः। संवर्धितमहावृद्धिर्वृद्धिसिद्धिप्रवर्धनः। दन्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः। मदनाव्यत्याश्रिताङ्घ्रिः कृतवैमुख्यदुर्मुखः। विघ्नसम्पल्लवः पद्मः सर्वोन्नतमदद्रवः। विघ्नकृन्निम्नचरणो द्राविणी शक्तिसत्कृतः। तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक्। मोहिनी मोहनो भोग दायिनी कान्तिमण्डनः। कामिनी कान्तवक्त्रश्री प्रधिष्ठितवसुन्धरः। वसुधारा मदोन्नादो महाशङ्खनिधिप्रियः। नमद्वसुमतीमाली महापद्मनिधिः प्रभुः। सर्वसद्गुरुसंसेव्यः शोचिष्के सहृदाश्रयः। ईशानमूर्धा देवेन्द्र शिखः पवननन्दनः। प्रत्युग्रनयनो दिव्यो दिव्यास्त्रशतपर्वधृक्। ऐरावतादिसर्वाशा वारणो वारणप्रियः। वज्राद्यस्त्रपरीवारो गणचण्डसमाश्रयः। जया जय परिकरो विजया विजयावहः। अजयार्चितपादाब्जो नित्यानन्दवनस्थितः। विलासिनी कृतोल्लासः शौण्डी सौन्दर्यमण्डितः। अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः। ज्ञानाश्रयः क्रियाधार इच्छाशक्तिनिषेवितः। सुभगा संश्रितपदो ललिता ललिताश्रयः। कामिनी पालनः काम कामिनी केलिलालितः। सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः। गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः। नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः। रौद्री मुद्रितपादाब्जो हुं बीजस्तुङ्गशक्तिकः। विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः। अमृताब्धिकृतावासो मदघूर्णितलोचनः। उच्छिष्टोच्छिष्टगणको गणेशो गणनायकः। सार्वकालिकसंसिद्धिर्नित्यसेव्यो दिगम्बरः। अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः। अनाविलो प्रतिहतिर्च्युतोऽमृतमक्षरः। अप्रतर्क्योऽक्षयो जय्यो नाधारो नामयो मलः। अमेयसिद्धिर्द्वैतं घोरोऽग्निसमाननः। अनाकारोऽब्धिभूम्यग्निबलघ्नो व्यक्तलक्षणः। आधारपीठमाधार आधाराधेयवर्जितः। आकुकेतन आशा पूरक आकुमहारथः। इक्षुसागर मध्यस्थ इक्षुभक्षणलालसः। इक्षुचापातिरेकश्री ऋक्षुचापनिषेवितः। इन्द्रगोपसमानश्री रिन्द्रनीलसमद्युतिः। इन्दीवरदलश्याम इन्दुमण्डलमण्डितः। इध्मप्रिय इडाभाग इडावानिन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशान मौलिरीशान ईशान प्रिय ईतिहा। ईषिणात्रयकल्पान्त ईहा मात्र विवर्जितः। उपेन्द्र उडुभृन्मौलि रुडुनाथ करप्रियः। उन्नतानन उतुङ्ग उदारस्त्रिदशाग्रणीः। ऊर्जस्वानूष्ममलमद ऊहापोह दुरासदः। ऋग्यजुः सामनयन वृद्धिसिद्धिसमर्पकः। ऋजुचित्तैकसुलभो ऋणत्रयविमोचनः। लुप्तविघ्नः स्वभक्तानां लुप्तशक्तिः सुरद्विषां लुप्तश्रीर्विमुखार्चानां लूता विस्फोटनाशनः एकारपीठमध्यस्थ एकपादकृतासनः एजिताखिलदैत्यश्री रेधिताखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्य मैहिकामुष्मिकप्रदः ऐरङ्मदसम्मोन्नमेष ऐरावतसमाननः ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः औदार्यनिधिरोद्वत्य धैर्य औन्नत्यनिः समः अङ्कुशः सुरनागानामङ्कुशाकारसंस्थितः अह समस्तविसर्गान्त पदेषु परिकीर्तितः कमण्डलुधरः कल्पः कपर्दी कलभाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कदम्बगोलकाकारः कुष्माण्डगणनायकः कारुण्यदेहः कपिलः कथकः कटिसूत्रभृत् खर्वः खड्गप्रियः खड्गः कान्तानन्तस्थखनिर्मलः खलवाटशृङ्गनिलयः खट्वाङ्गी खदुरासदः गुणाढ्यो गहनो गद्यो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुडाब्धिस्थो गुरुगम्यो गुरुर्गुरुः घण्टाघर्घरिकामाली घटकुम्भो घटोदरः चण्डश्चण्डेश्वरश्चण्डी चण्डेशश्चण्डविक्रमः चराचरपिता चिन्ता मनिश्च वर्णलालसः छन्दश्छन्दोद्भवश्छन्दो दुर्लक्षश्छन्दविग्रहः जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः जप्यो जपपरो जाप्यो जिह्वा सिंहासनप्रभुः श्रवद्गण्डोलसद्धान झङ्कारि भ्रमराकुलः टङ्कारस्फारसङ्ग्रावष्टङ्कारमणिनूपुरः तद्वयी पल्लवान्तस्थ सर्वमन्त्रेषु सिद्धिदः डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः ढक्कानिनादमुदितो ढोङ्को ढुण्डिविनायकः तत्त्वानां प्रकृतिस्तत्त्वं तत्त्वं पदनिरूपितः तारकान्तरसंस्थान स्तारकस्तारकान्तकः स्थाणुः स्थाणुप्रियः स्थाता स्थावरं जङ्गमं जगत् दक्षयज्ञप्रमथनो दाता दानं दमोदया दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः दन्तप्रभिन्ना भ्रमालो दैत्यवारणदारणः दंष्ट्रालग्नद्वीपघटो देवार्थनृगजाकृतिः धनं धनपतेर्बन्धुर्धनदो धरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदम् परात्परः पशुपतिः पशुपाशविमोचनः पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः पद्मप्रसन्नवदनः प्रणताज्ञाननाशनः प्रमाणप्रत्ययातीतः प्रणतार्तिनिवारणः फणिहस्तः फणिपतिः फुत्कारः फणितप्रियः बाणार्चिताङ्घ्रियुगलो बालकेलिकुतूहली ब्रह्म ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः बृहन्नादग्रचित्कारो। ब्रह्माण्डावलिमेखलः। भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोग दाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तो मनोमयः। मेखलाहीश्वरो मन्द गतिर्मन्दनिभेक्षणः। महाबलो महावीर्यो महाप्राणो महामनाः। यज्ञो यज्ञपतिर्यज्ञ गोप्ता यज्ञफलप्रदः। यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। राज्यरक्षाकरो रत्न गर्भो राज्यसुखप्रदः। लक्षो लक्षपतिर्लक्ष्यो लयस्थो लड्डुकप्रियः। लासप्रियो लास्यपरो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः। वामदेवो विश्वनेता वज्रिवज्रनिवारणः। विवस्वद्बन्धनो विश्वाधारो विश्वेश्वरो विभुः। शब्दब्रह्म समप्राप्यः शम्भुशक्तिगणेश्वरः। शास्ता शिखाग्रनिलयः शरण्यः शम्बरेश्वरः। षड्ऋतुकुसुमस्रग्वी षडाधारः षडक्षरः। संसारवैद्यः सर्वज्ञः सर्वभेषजभेषजम्। सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदकः। सिन्दूरितमहाकुम्भः सद्सद्भक्तिदायकः। साक्षी समुद्रमथनः स्वयं वेद्यः स्वदक्षिणः। स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी। हंसो हस्तिपिशाचीशो हवनं हव्यकव्यभुक्। हव्यं हुतप्रियो हृष्टो हृल्लेखामन्त्रमध्यगः। क्षेत्राधिपः क्षमाभर्ता क्षमाक्षमपरायणः। क्षिप्रक्षेमकरः क्षेमा नन्दः क्षोणीसुरद्रुमः। धर्मप्रदोऽर्थदः काम दाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। आभिरूप्यकरो वीर श्रीपदो विजयप्रदः। सर्ववश्यकरो गर्भ दोषहा पुत्रपौत्रदः। मेधादः कीर्तिदः शोक हारी दौर्भाग्यनाशनः। प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः। पराभिचारशमनो दुःखहा बन्धमोक्षदः। लवस्त्रुटिः कलाकाष्ठा निमेषस्तपरक्षणः। घटीमुहूर्तः प्रहरो दिवानक्तमहर्निशम्। पक्षो मासर्त्वयनाब्द युगं कल्पो महालयः। राशिस्तारातिथिर्योगो वारः करणमंशकम्। लग्नं होराकालचक्रं मेरुः सप्तर्षयो ध्रुवः। राहुर्मन्दः कविर्जीवो बुधो भौमः शशी रविः। कालः सृष्टिः स्थितिर्विश्वं स्थावरं जङ्गमं जगत्। भूरापोऽग्निर्मरुद्व्योमा हङ्कृतिः प्रकृतिः पुमान्। ब्रह्मा विष्णुः शिवो रुद्र ईशः शक्तिः सदाशिवः। त्रिदशाः पितरः सिद्धा यक्षा रक्षांसि किन्नराः। सिद्धविद्याधरा भूता मनुष्याः पशवः खगाः। समुद्राः सरितः शैला भूतं भव्यं भवोद्भवः। सांख्यं पातञ्जलं योगं पुराणानि श्रुतिः स्मृतिः। वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम्। वैखानसं भागवतं मानुषं पाञ्चरात्रकम् शैवं पाशुपतं काला मुखं भैरवशासनं शाक्तं वैनायकं सौरं जैनमार्हत संहिता सद्सद्व्यक्तमव्यक्तं सचेतनं चेतनं बन्धो मोक्षः सुखं भोगो योगः सत्यमणुर्महान्। स्वस्ति हुं फट् स्वधा स्वाहा श्रोषड् वोषड् वशन्नमः। ज्ञानं विज्ञानमानन्दो बोधः संवित्समो समः। एक एकाक्षराधार एकाक्षरपरायणः। एकाग्रधीरेकवीर एकोनेकस्वरूपधृक्। द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्वीपरक्षकः। द्वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयातिगः। त्रिधामा त्रिकरस्त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः। चतुर्विधवचोवृत्ति परिवृत्ति प्रवर्तकः। चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्भुजः। चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः। चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्य पञ्चकृत्तमः। पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः। पञ्चतालः पञ्चकरः पञ्चप्रणवमातृकः। पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः। पञ्चभक्षप्रियः पञ्चबाणः पञ्चशिखात्मकः। षट्कोणपीठः षट्चक्र धामा षड्ग्रन्थिभेदकः। षडङ्गध्वान्तविध्वंसी षडङ्गुलमहाहृदः। षण्मुखः षण्मुखभ्राता षड्शक्तिपरिवारितः। षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः। षट्तर्कदूरः षट्कर्मा षड्गुणः षड्रसाश्रयः। सप्तपातालचरणः सप्तद्वीपोरुमण्डलः। सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिगणवन्दितः। सप्तच्छन्दोनिधिः सप्त होत्रः सप्तस्वराश्रयः। सप्ताब्धिकेलिकासारः सप्तमातृनिषेवितः। सप्तच्छन्दो मोदमदः सप्तच्छन्दो मखप्रभुः। अष्टमूर्तिर्ध्येयमूर्तिरष्टप्रकृतिकारणम्। अष्टाङ्गयोगफलभृदष् अष्टपत्राम्बुजासनः। अष्टशक्तिसमानश्रीरष्टैश्वर्यप्रवर्धनः। अष्टपीठोपपीठश्रीरष्टमातृसमावृतः। अष्टभैरवसेव्योष्ट वसुबन्धोष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्ति रष्टद्रव्यहविः प्रियः। नवनागासनाध्यासी नवनिध्यनुशासितः। नवद्वारपुरावृत्तो नवद्वारनिकेतनः। नवनाथ महानाथो नवनागविभूषितः। नवनारायणस्तुल्यो नवदुर्गानिषेवितः। नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः। दशात्मको दशभुजो दशदिक्पतिवन्दितः। दशाध्यायो दशप्राणो दशेन्द्रियनियामकः। दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः। एकादशमहारुद्रैः स्तुतश्चैकादशाक्षरः। द्वादशद्विदशाष्टादि दोर्दण्डास्त्रनिकेतनः। त्रयोदशभिदाभिन्नो विश्वे देवाधिदैवतम्। चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभुः। चतुर्दशाद्यविद्याढ्यश्चतुर्दश जगत्पतिः। साम पञ्चदशः पञ्च। दशीशीतांशुनिर्मलः। षोडशाधारनिलयः षोडशस्वरमातृकः। षोडशान्तपदावासः षोडशेन्दुकलात्मकः। कला सप्तदशी सप्तदशः सप्तदशाक्षरः। अष्टादशद्वीपपति रष्टादशपुराणकृत्। अष्टादशोषधिसृष्टिर् अष्टादशविधिः स्मृतः। अष्टादशलिपिव्यष्टि समष्टिज्ञानकोविदः। एकविंशः पुमानेक विंशत्यङ्गलिपल्लवः। चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपुरुषः। सप्तविंशतितारेशः सप्तविंशतियोगकृत्। द्वात्रिंशद्भैरवाधीशस् चतुस्त्रिंशन्महाहृदः। षट्त्रिंशत्तत्त्वसम्भूतिर् अष्टत्रिंशत्कलात्मकः। नमदेकोनपञ्चाशन् मरुद्वर्गनिरर्गलः। पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः। पञ्चाशद्विष्णुशक्तीशः पञ्चाशन्मातृकालयः। द्विपञ्चाशद्वपुः श्रेणी त्रिषष्ट्यक्षरसंश्रयः। चतुष्षष्ट्यर्थनिर्णेता चतुष्षष्टिकलानिधिः। चतुष्षष्टिमहासिद्धि योगिनी वृन्दवन्दितः। अष्टषष्टिमहातीर्थ क्षेत्रभैरववन्दितः। चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः। शतानन्दः शतधृतिः शतपत्रायतेक्षणः। शतानीकः शतमखः शतधारावरायुधः। सहस्रपत्रनिलयः सहस्रफणिभूषणः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः। दशसाहस्रफणिभृत् फणिराजकृतासनः। अष्टाशीतिसहस्राद्य महर्षिस्तोत्रपाठितः। लक्षाधारः प्रियाधारो लक्षाधारमनोमयः। चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः। चतुरशीतिलक्षाणां जीवानां देहसंस्थितः। कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः। शिवोद्भवाद्यष्टकोटि व्यानायकधुरन्धरः। सप्तकोटिमहामन्त्र मन्त्रितावयवद्युतिः। त्रयस्त्रिंशत्कोटिसुरश्रेणीप्रणतपादुकः। अनन्तनामानन्तश्रीरनन्तोऽनन्तसौख्यदः। ॐ इति वैनायकं नाम्नां सहस्रमिदमीरितम्। इति श्रीगणेशसहस्रनाम स्तोत्रं सम्पूर्णम्। ॐ।